अथ षष्ठोऽध्यायः। गोकर्णवर्णनम्। नामधारक उवाच। शैवं तत्र गणेशेन कुतो लिङ्गं प्रतिष्ठितं, सज्जनाश्रयमेतत्तु कथं श्रावय मे मुने। सिद्ध उवाच। विष्णुवाज्ञया गणेशेन रावणात्तं प्रतिष्ठितं, शैवं लिङ्गं ततोऽत्रासन् देवाः सन्तोऽप्यदशृणु। भजन्तीं मृण्मयं लिङ्गं कैलासाप्त्यै तु रावणः, प्रसूम्निषिध्य शेषाद्रिं श्रीमानाहर्तुमाययौ। हठात् कैलासमुद्धर्तुमुत्कमोजस्विनं शिवः, लोकोत्पातभिया गौर्या स्तुतो गाधोऽवरोधयत्। सोऽपि मृत्युन्मुखीभूतो ध्यानतुष्टेन शम्भुना, समुद्धृतो दशमुखस्तत्तुष्ट्यै साध्वगायत। सुस्वरं साङ्गरागाढ्यं माधुर्यं स्वर्णमुत्तमं, कालोचितं जगौ गीतं ततानद्धघनारयुक्। प्राणिमात्रमनोहारि दिव्यं गानं स शङ्करः, प्रीतो ब्रवीत् साधुगीतं रावणेष्टं वरं वृणु। रावण उवाच। पूर्मेऽन्यदुर्लभा हैमी श्रीर्दासीदैव विद्विधिः, मृत्युर्दासोऽनुगा देवास्तन्मे न क्वापि दुर्लभम्। मात्राज्ञप्तोऽस्मि कैलासमानेतुं भो त्वयान्वितं, देहि मे वरणीयार्थं भगवन् वरदोऽसि चेत्। शिव उवाच। कैलासेन तु किं साध्यं प्राणलिङ्गं ततोऽधिकं, गृहाणानेन मादृक्त्वं पूस्ते कैलासवद्भवेत्। स्थाप्यते यत्र तत्रैव सुस्थिरं प्रतितिष्ठति, तस्मात् स्थापय पुर्येव धृत्वेदं कर्म मा कुरु। इत्युक्त्वा तत्करे लिङ्गं भक्त्या कृष्टमना ददौ, रावणोऽप्यतिसन्तुष्टो ययौ लङ्कां खलाग्रणीः। ज्ञात्वैतन्नारदो योगी शशंस ब्रह्मणेऽपि सः, विष्णवेद्राक्त्रयोपीशं गत्वोचुः किं कृतं त्विदं। बद्धाः सर्वे मरायेन प्रसिद्धो लोककण्टकः, राक्षसः प्राणिमात्राशी त्वत्समः स कथं कृतः। शिव उवाच। भक्त्या कृष्टं मनो मेद्यतेन गानादिना ततः, दत्तं लिङ्गं मया हर्षात् सनाद्यापि पुरं गतः। व्याजेनैव खलो जय्य इत्युक्त्वा प्रेरयन्मुनिं, विघ्नेशं च तदा विष्णुर्लिङ्गाहरणहेतवे। नारदस्त्वञ्जसा योगी गत्वाग्रे रक्षसोऽब्रवीत्, आयातोऽसि कुतो ब्रूहि रावणद्राक् क्व गच्छसि। रावणस्त्वब्रवीद् ब्रह्मन् तोषयित्वाद्य शङ्करं, लब्ध्वा लिङ्गं पुरं यास्ये पश्येदं शैवमुत्तमम्। तत्प्रेक्ष्योचे मुनिरक्षः शृण्वेकः सैरभाषणः, मृगयायां हतो ब्रह्म हरीशैर्दुर्धरो मृगः। तैस्त्रीण्याप्तानि लिङ्गानि तच्छृङ्गेभ्यस्तदात्मवत्, मतान्यैषं त्विदं दैवाल्लब्धं सायुज्यदं विभोः। सोऽप्याहनाद्य श्रोतव्यं गन्तव्यं सत्वरं मुने, क्वातीत्यसन्ध्यां यासीति मुनिनोक्त उपाविशत्।
अत्रान्तरे गणेशोऽपि वर्णिलिङ्ग्याययौ सतं करे कृत्वा ब्रवीत् कोऽसि कस्य पुत्रः क्व गच्छसि सोऽप्याहो मा शङ्करौ मे पितरौ देयमस्ति ते किं ताभ्यां भो न चेत् पाणिं मोचयाशु बिभेम्यहं रावणोऽप्याह नादेयं ताभ्यां लिङ्गं क्षणं वह हैमीं मे गौरवाल्लङ्कां दर्शयामि सुखं वस बालेनैवोरुलिङ्गं नो धार्यतेऽपि न गम्यते लङ्काघोरेत्यपि प्रोक्तः सतमाश्वास्य तद्ददौ दत्तलिङ्गोऽब्धितीरे ससान्ध्यां कर्तुं क्रियां ययौ बालोऽप्याहत्रिराहूय नागते स्थापयामि कौ इत्युक्त्वा किञ्चिद्विश्रम्य स्वः पश्यत्सु सुरेषु तं त्रिराहूय हरिं स्मृत्वा लिङ्गं सोऽस्थापयद्भुवि सोऽप्येत्यस्थापितं दृष्ट्वा सन्ताड्यार्भं भुजैस्तु तत् उद्धर्तुमैच्छत् क्ष्मातेन च कम्पेऽप्यचलं तु तत् महाबलेश्वर इति लिङ्गं तत्संहितं ततः गोकर्णवद्बलोद्धृत्या जातं तत्संहितं स्थलं कैलासोऽयं क्षितौ साक्षाद्यत्रेशः परिवारयुक् सदा जागर्त्यतस्तत्र स्थिता देवर्षिसज्जनाः देवर्ष्यसुररक्षोन्नृतिर्यग्भिर्यत्र शङ्करात् लब्धोऽभीष्टो वरो नान्यदितः सत्पावनं स्थलम् शृणु किञ्चिद्वसिष्ठेन शप्तो ज्ञानकृतागसः राक्षसत्वं 12 प्रापमित्रसहो नृपः तदाहनद्विजं तत्स्त्रीः शापान्ते नृपपूर्ववत् भूत्वाप्येष्यसि मच्छापाद्रतेन्तमिति तं जगौ अथैष पूर्ववद्भूत्वा स्वं राज्यं प्राप्य दुःखितः स्मरातुरायै महिष्यै साध्वी शापं शशंसराट् ततः खिन्नावुभौ तीर्थयात्रासक्तौ यदृच्छया आयान्तं गौतमं दृष्ट्वा सर्वं तस्मै शशंसतुः गौतमोऽप्याह भौमाभिर्गोकर्णे घौघहारिणि कामिकल्पद्रुमे क्षेत्रे किं भवेद् ब्रह्महत्यया तीर्थानि सर्वतो यानि शैवलिङ्गानि ताः शिलाः लिङ्गतीर्थमये तत्र दिव्ये किं दुर्लभं नृणाम् शृणु तत्र मया दृष्टा चण्डाल्येकामृता तु तां शिवदूता विमानेन कैलासं नेतुमागताः मया पृष्टास्तु ते प्रोचुः प्राग्वृत्तं शृणु गौतम प्राग्भवे विप्रकन्येयं बाल्ये भूद्विधवा विधेः तन्वी कामपरा नित्यं युवसौन्दर्यमोहिता वृत्वा कान्तं विशम्भेजे सौपपत्यं रहोऽपि तत् जातं लोकप्रसिद्धं हिमलो नाच्छाद्यतेऽपि कैः सम्बन्धिनस्तु तां त्यक्त्वा प्रायश्चित्तं तदा भजन् ततो रेमेपशङ्कं सा पानासक्ता मदोद्धता विषः कुटुम्बिनी भूत्वा कन्दर्पहतचेतना प्रमत्तासैकदा वत्सं मेषभ्रान्त्या निहत्यकं स्थापयित्वात्तु मन्येद्युशेषं पक्त्वा चखादः
ज्ञात्वाथ गोशिरोजारभीत्या निक्षिप्य तद्भुवि व्याघ्रेणापहृतो वत्सः शिवेत्थं पर्यदेवयत् इत्याद्यवाच्यपापानि कृत्वा प्रेत्य स्वकैः समं दारुणां दुर्गतिं भुक्त्वा जाते दृश्यघशेषतः जन्मतोऽस्यागलत्कुष्ठ आन्ध्ये सत्यपि रक्षिता पितृभ्यां तावपि मृतौ ततो नाथारुरोदसा सङ्गत्य यात्रिकैः सत्र माघे दैवादिहागता क्षुधिता शिवरात्रौ सा यया चेन्नं सुदीनवाक् जनैस्तदाशनाभावात् प्रसारितकरेऽर्पितं बिल्वमाघ्राय तत्याजमत्वा भक्ष्यं सुदुःखिता लिङ्गे त्यक्तं तु तत्पूजा श्रुतमन्हीशकीर्तनम् उपवासोशनाभावाद्दुःखाज्जागरणं निशि एवं साङ्गं व्रतं जीर्णं तेन भूत्वा सुनिर्मला मृताद्यात्र शिवाज्ञप्ता स्म आनेतुमिमां द्रुतं तैरित्युक्त्वामृतं सिक्त्वा विमानाग्र्ये निधायतां जग्मुः कैलासं सहोत्थः क्रियागतिरियं त्विह विदुषस्तु फलाधिक्यं ज्ञात्वेदं गच्छमुच्यसे तच्छ्रुत्वा द्राङ्नृपो गत्वा क्षणान्मुक्तो बभूवः गोकर्णमीदृशं क्षेत्रं सत्तमं सज्जनाश्रयम् अतस्तत्रैव तस्थौ हि श्रीपादः साधुजीवनः मोचयित्वा सतोऽब्दां स्त्रींस्तत्रोषित्वा गतागतात् कृष्णातटे कुरुपुरं प्राप्यादृश्योऽभवत् स तु इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे गोकर्णवर्णनं नाम षष्ठः। अवधूतचिन्तन श्रीगुरुदेवदत्त।